नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेश प्राणनिलयः प्राणान् रक्षातु मे हरे आकाशराट्सुतः सुरानादात्मानं मे सदावतु देवदेवोत्तमोपयादेहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गां भजानिरीश्वरः पालयेन्मान्मकं कर्म साफल्यं न प्रयच्छतु या एतद्वज्रकवचमभ्येत् मवेद्यं वेङ्कटेशितु सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः इति मार्कण्डेयकृत वेङ्कटेश्वरवज्रकवचम् नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेश प्राणनिलयः प्राणान् रक्षातु मे हरे आकाशराट्सुतः सुरानादात्मानं मे सदावतु देवदेवोत्तमोपयादेहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गां भजानिरीश्वरः पालयेन्मान्मकं कर्म साफल्यं न प्रयच्छतु या एतद्वज्रकवचमभ्येत् मवेद्यं वेङ्कटेशितु सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः इति मार्कण्डेयकृत वेङ्कटेश्वरवज्रकवचम् नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेश प्राणनिलयः प्राणान् रक्षातु मे हरे आकाशराट्सुतः सुरानादात्मानं मे सदावतु देवदेवोत्तमोपयादेहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गां भजानिरीश्वरः पालयेन्मान्मकं कर्म साफल्यं न प्रयच्छतु या एतद्वज्रकवचमभ्येत् मवेद्यं वेङ्कटेशितु सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः इति मार्कण्डेयकृत वेङ्कटेश्वरवज्रकवचम् नारायणं परब्रह्म सर्वकारणकारणं प्रपद्ये वेङ्कटेशाख्यं तदेव कवचं मम सहस्रशीर्षपुरुषो वेङ्कटेशशिरोवतु प्राणेश प्राणनिलयः प्राणान् रक्षातु मे हरे आकाशराट्सुतः सुरानादात्मानं मे सदावतु देवदेवोत्तमोपयादेहं मे वेङ्कटेश्वरः सर्वत्र सर्वकालेषु मङ्गां भजानिरीश्वरः पालयेन्मान्मकं कर्म साफल्यं न प्रयच्छतु या एतद्वज्रकवचमभ्येत् मवेद्यं वेङ्कटेशितु सायं प्रातः पठेन्नित्यं मृत्युं तरति निर्भयः इति मार्कण्डेयकृत वेङ्कटेश्वरवज्रकवचम्